एवं सततयुक्ताये भक्ता स्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्ततमा। श्रीभगवान् उवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया पर्योपेतास्ते मे युक्ततमा मता। एत्वक्षरं निर्देशं व्यक्तं पर्युपासते सर्वत्र चिन्तं च कूटस्थमचलं ध्रुवं सन्नियं वेनिन्दे ग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामे सर्वभूतहिते रतः। क्लेशोऽधिकतरस्तेषां व्यक्तसकटचेतसाम् अव्यक्ता गति दुर्गं देहद्विरवाप्यते। एतु सर्वाणि कर्माणि मयि सन्न्यास्य मत्परा अनन्यैव योगेन ध्यायाङ्कात उपासते मय्येव मन अर्थस्व अथ तेषामहं समुद्रता मृत्यु संसारसागरात् भवामि न चिरनपाथ मय्यावेशितचेतसां। मय्येव मन आतस्व मयि बुद्धिं निवेशय निवस्यसि मय्येव अत बुद्ध्वा संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासे योगेन ततो मामिच्छाप्तु धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्मो परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिवाप्यते। अथेदप्यशक्तोऽसि कर्तुमध्यगमाशितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानं व्यासाजज्ञा ध्यानान्त विशिष्यते ध्यानान्त सर्वकर्मफलत्यागं त्यागाच्छा निरन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कार समदुःखः सुखश्रमी सन्तुष्टं सततं योगी तथात्मा दृढनिश्चय। मय्यर्पितमनो बुद्धियो यो मद्भक्तः स मे प्रिय यस्मान्निधीयते लोको